राहुस्तोत्रम् अस्य श्री राहुस्तोत्रस्य वामदेव ऋषिः गायत्री छन्दः राहुर्देवता राहुप्रीत्यर्थं जपे विनियोगः राहुदानवमन्त्री च संविका चित्तनन्दनः अर्धकाय सदा क्रोधी चन्द्रादित्यविमर्दनः रौद्रो रुद्रप्रियो दैत्य स्वभानुर्भानुमीतिदः ग्रहराज सुधापायी राकातिथ्यभिलाषुकः कालदृष्टिः कालरूप श्रीकष्टहृदयाश्रयः विदुन्तुदसंविकेयो घोररूपो महाबलः ग्रहपीडाकरो दृष्टि रक्तनेत्रो महोदरः पञ्चविंशति नामानि स्मृत्वा राहुं सदा नरः यः पठेन्मतिपीडा तस्य नश्यति केवलम् विरोग्यं पुत्रम् अतुलां श्रियं धान्यं पशूंस्तथा ददाति राहु तस्मै यः पठते स्तोत्रमुत्तमं सततं पठते यस्तु जीवेत् वर्षशतं नरः इति श्रीस्कन्दपुराणे राहुस्तोत्रं सम्पूर्णम्।